नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। पाकिस्तानराष्ट्रे अतितीव्रवृष्टिकारणात् खैबर पख्तून् प्रदेशे दुरापन्ने आकस्मिकप्रलये भूस्खलने च मृतानां संख्या 7,300 अभवत्। मृतेषु च 13 बालकाः अन्तर्भवन्ति। 48 होराणाम् आभ्यन्तरे एव एतावदधिके जनाः मृत्युमापन्नाः। दुरन्तनिवारणसेनया रक्षाप्रवर्तनानि आरब्धानि। वृष्टिः आगस्ट् मासस्य 18 दिनाङ्कपर्यन्तम् अनुवर्तिष्यते इति पर्यावरणविभागेन निगदितम्। प्रतिपक्षनेतुः राहुल गान्धी महोदयस्य सम्मतिविषये अत्याचार आरोपणं निषिध्य तथा बिहार राज्यस्य तीव्रसम्मतिदायकपरिष्काराणि न्यायीकृत्य च मुख्यनिर्वाचन कमीशनर ज्ञानेश कुमार सम्मेलने प्रस्तावनाम् अदात्। एकवारस्य अन्तरे सत्यवाङ्मूलसहितं निर्णयं न दीयन्ते तर्हि राहुल गान्धी महोदयः निर्व्याजरूपेण खेदप्रकटनं कर्तव्यमिति च मुख्यनिर्वाचक कमीशन प्रस्तौति स्म। निर्वाचनसङ्घस्य भरणपक्षम् उत प्रतिपक्षमिति भेदः नास्ति। निर्वाचनफलात् परं 45 दिनस्य अन्तरे राष्ट्रियसङ्घस्य अत्याचार आरोपणं दातुम् अवकाशः अस्ति। ततः परम् अडिस्थानरहित आरोपणानि उन्नयितुम् अर्हता च नास्ति इति श्री ज्ञानेश कुमार प्रस्तावयामास। धन्यवादः।